सम्नो मित्र संवर्णः सम्नो भवत्तरियमा सम्नो इन्द्रो बृहस्पतिः सम्नो विष्णुरुद्रमः नमो ब्रह्मणे नमस्ते वाय त्वामेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं मम भवदिष्यामि हृदं वदिष्यामि सत्यं वदिष्यामि तन्मां भवतु तद्वक्तारं भवतु भवतु माम् भवतु वक्तारम् ॐ शान्ति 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 हरि ॐ शिवरामदेव भद्रं पश्येमाक्षवीर्यलक्ष्मा श्रीरयं गणेशुभाषुमी पशेम देवनि कञ्जदायुः स्वस्ति नो स्वस्ति न पूषा विश्ववेदा स्वस्ति न सत्स्ववरिष्ठमे स्वस्ति न बृहस्पति दधातु ॐ शान्ति शान्ति शान्तिः हरिः ॐ